वेतालस्य अन्वेषणं कुर्वन् भवति। सर्वदा यां कामपि कथां श्रावयित्वा वेतालः धावति। अद्य वेतालं गृहीत्वा योगिवर्याय दातव्यमेव इति निश्चयं कृत्वा आगच्छति। अत्र वेतालः एव विक्रमस्य प्रतीक्षां कुर्वन् अस्ति। अरे, अत्र वेतालः न दृश्यते खलु? कुत्र गतवान् स्यात्? लोकेशन् मध्ये पश्यामि। अरे, वेताल सर्वदा पिप्पलवृक्षस्य उपरि भवति। अद्य अत्र किमर्थम् अस्ति? अयि भो विक्रम, आगतवान् वा? बहु सम्यक्। तत्र नेट्वर्क् नास्ति, अतः अत्र आगतवान्। ममापि दूरवाणीं दृष्ट्वा जामिता जाता। कोऽपि वार्तालापं कर्तुम् आवश्यकः आसीत्। भवान् एव आगतवान्। अरे वेताल, पुनः पुनः तदेव एकः राजकुमारः आसीत्, एका राजकुमारी आसीत् इति पुरातनीं कथां मा वदतु। किञ्चित् नूतनं किमपि वदतु। अस्तु, तथा एव भवति। अधुना बहु उत्तमविषयं वदामि, अपि च दर्शयामि। भवन्तं नीत्वा मम पृष्ठं बाधते, अतः किञ्चित् कालं मया सह चलतु। अहं न नयामि। पश्य विक्रम, सावधानं शृणु। अद्य एकं नूतनं विषयं वदामि। इदानीन्तनकाले मानवाः कथं दूरवाण्याः दासाः भवन्ति इति दर्शयामि। भोजनं करोतु पुत्री, सम्यक् भोजनं करोति चेदेव शक्तिः वर्धते खलु। मास्तु मास्तु, समयः नास्ति स्वस्ति, कृपया खादतु पुत्री। मम इदानीं बहूनि कार्याणि सन्ति। सर्वदा एतदेव वाक्यं, भोजनं करोतु इति। पितः भोजनं कारयति वा? अहं व्यस्तः अस्मि। आन्लैन् मध्ये प्रवचनं शृण्वन् अस्मि, न शक्यते। तत्र पश्यतु चन्दामामा। अरे, तत्र चटकः कियान् सुन्दरः अस्ति। दूरवाणीं दत्वा उपवेशयतु। शीघ्रं भोजनं करोति। पश्य विक्रमा, कियत् सरलं जातं कार्यं, परन्तु अस्माकं बाल्ये मातरः कष्टम् अनुभवन्ति स्म। किं वा सरलं न जाने। ईदृशेन अभ्यासेन बालानां मनोविकासः कुण्ठितः भवति, जानाति वा? तत् सर्वं न गणय, कार्यं सरलं जातं किल। परन्तु वेताल, शृणु, तत् सर्वम् अनन्तरं पश्यामः। अस्माकं प्रश्नोत्तरकार्यक्रमः तु अस्ति एव। आगच्छ, अग्रिमं दृश्यं दर्शयामि। पाकवस्तूनाम् आवलिं प्रेषितवती, आनीतवान् वा? का आवलिः? अहं न दृष्टवान् एव। आन्लैन् करोतु। तत्र हिडन् चार्जर्स् इति कियत् धनं गच्छति इति जानाति वा? भवती का? एतत् गृहसङ्ख्या 402 खलु? एतत् अस्माकं गृहं, गृहसङ्ख्या 302। देवा, हे भगवन्, अहो दौर्भाग्यं। दूरवाण्याः अन्तः एव पतन्ति वा जनाः? ओ, भवान् देवं स्मरति वा?
एतादृशी उत्तमा बुद्धिः कदा आगता भवतः? सर्वं भवतः सहवासेन मम उत्तमबुद्धिः आगता। मनुष्याणां दूरवाण्याः सहवासः, अतः तेषां बुद्धिः विनष्टा। इदानीं प्रश्नोत्तरीं प्रारम्भं कुर्मः वा? तिष्ठ विक्रम तिष्ठ, त्वरा मास्तु। अस्माकं युवकाः दूरवाणीजाले पतित्वा कथं क्लेशम् अनुभवति इति दर्शयामि। हरि ओं मित्राणि, हरि ओं मित्राणि। यदा वयं चत्वारः भवामः दूरवाणीं न पश्यामः। वयम् उत्तमछात्राः भवामः। उत्तमानि पुस्तकानि पठित्वा शब्दसम्पत्तिं वर्धिष्यामः। उत्तिष्ठत जाग्रत, प्राप्तवरान् निबोधत। एतस्य अर्थं जानाति वा? अमोघ सचित् दूरवाण्यां पश्यामः। अस्माभिः आरोग्यवर्धनं करणीयम्। आगच्छन्तु सर्वे चक्रासनं करिष्यामः। सम्यक् नास्ति मित्राणि, तत् कथं करणीयम्? दूरवाण्यां पश्यामः। अस्माभिः उत्तम आरोग्यार्थम् उत्तम आहारः खादनीयः। कुत्र लभ्यते? दूरवाण्यां पश्यामः। एवं कुर्मः चेत् दूरवाणीत्यागः न शक्यते, अतः कोऽपि उपायः चिन्तनीयः। मित्राणि, दूरवाण्याम् अन्विष्यामः। पश्य विक्रम, बालानां भोजनं कारयितुं दूरवाणी आवश्यकी। ज्येष्ठानां वस्तूनि आनयितुं दूरवाणी आवश्यकी। वृद्धानां तु दूरवाण्यामेव मुक्तिः। हा हा हा, दूरवाणी वेतालः, कामपि न त्यक्तवान्। सत्यं, कलिकालः दुष्टः अस्ति। कलिकालः दुष्टः न, मनुष्याणां विवेकः कार्यं न करोति। तर्हि भवतः कथा समाप्ता किल? आम्, समाप्ता। इदानीं वदतु विक्रम, सर्वैः दूरवाणी त्यक्तव्या वा? तन्त्रज्ञानं विकसितम् अस्ति। तन्त्रज्ञानात् दूरं गन्तव्यं वा? अथवा दुष्परिणामग्रस्ताः जनाः अलसाः भवेयुः वा? न बेताल, एतावत् प्रगतिं साधितवन्तः वयं तन्त्रज्ञानात् दूरं गच्छामः चेत् सा मूर्खता एव। अति अमृतमपि विषायते। तन्त्रज्ञानस्य उपयोगः विवेचनबुद्ध्या करणीयः। दूरवाणी उपयोगः अपि तथैव। शब्बास् विक्रम, भवतः तीक्ष्णबुद्धिं, मुक्तं मानसिकतां च अहं प्रशंसामि। उत्तरं सम्यक् एव, परन्तु मम नियमानुसारं सम्भाषणं कृतवान् इति कारणतः अहं गमिष्यामि। वेताल, वेताल।